आचार्य द्वितीय खंड है, साहित्य विभाग है। तृतीय प्रश्न पत्रम काव्य प्रकाशे सप्तमोल्लास है, रस दोष विवेचनम भाग पंचम है। दिनांक 21 अगस्त 2020। अहम डॉक्टर सीताराम शर्मा, प्राचार्य विभागाध्यक्ष हैं, राजकीय धूलेश्वर आचार्य संस्कृत महाविद्यालय मनोहरपुर जयपुरम। सांप्रतम रस दोष विवेचनांतरे आचार्य मम्मटानुसारम काव्यस्य आत्मा रस है। आत्मवत रसस्य ये अपकर्षकाः ये अपकारं कुर्वन्ति रसस्य चमत्कारजन्य रसस्य अवबोधने बाधा उत्पादनं कुर्वन्ति ये ते दोषाः इति उच्यन्ते। आचार्यानुसारं रसदोषाः विवेचिताः। व्यभिचारी रस स्थायिनां भावानां शब्दवाच्यता कष्टकल्पनया व्यक्तिरनुभाव विभावयो प्रतिकूल विभावादिग्रहो दीप्ति पुनः पुनः एकांडे प्रथनच्छेदौ अंगस्याप्यति विस्तृति अंगिनो अननुसंधानम प्रकृतिनां विपर्ययः अनंगस्याभिधानं च रसे दोषा स्युरीदृशाः। अत्र आचार्येण त्रयोदश दोषाः समुद्रताः स्वग्रंथे, अर्थात रसदोषाः त्रयोदशाः। क्रमानुसारेण व्यभिचारी भाव स्वशब्दवाच्यता, द्वितीय रस स्वशब्दवाच्यता, तृतीय स्थायी भाव स्वशब्दवाच्यता, चतुर्थ अनुभाव कष्ट कल्पनाभिव्यक्ति, पंचमो विभाव कष्ट कल्पनाभिव्यक्ति, षट प्रतिकूल विभावादिग्रहणम, सप्तमो रसस्य वारं वारं दीप्ति, अष्टम अनवसरे विस्तारम, नवमो अनवसरे विच्छेदम, दशमः अप्रधानस्य अंगस्य अत्यधिक विस्तारम, एकादशो अंगी प्रधानस्य रसस्य त्यागम विस्मृतं वा, द्वादश प्रकृतिनां पात्राणां विपर्ययः, त्रयोदश अनंगस्य प्रकृतस्योपकारके न सति कथनम। इत्थम अनुभूयते काव्ये रसदोषाः कविभिः। क्रमानुसारं तेषां विवेचनं सोदाहरणेन प्रस्तूयते। अत्र व्यभिचारी भाव स्वशब्द वाच्यता, यत्र व्यभिचारी भावानां स्वकथनेन नामेन प्रयोगं भवति, यदा यथा व्रीडा लज्जादीनां शब्दानां वाचकत्वं प्राप्यते तत्र दोषो अयं वर्तते। यथा उदाहरणं स व्रीडा दयितानने सकरुणा मातंगचर्मांबरे सत्रासा भुजगे स विस्मयरसा चंद्रे मृतस्यन्दिनी शेर्षा जहनुसुतावलोकन विधौ दीना कपालोदरे पार्वत्या नवसंगम प्रणयिनी दृष्टि शिवायास्तु। अत्र सव्रीडा स्थाने यदि व्यनम्रः, सकरुणा मुकुलितः, सत्रासा स्थाने शोतकंपा, सविस्मयरसा स्थाने निवेशरहिता, शेर्ष्या स्थाने मीलदभ्रु तथा दीना स्थाने म्लाना यदि क्रियते चेत व्यभिचारी भावानां स्वशब्दवाच्यता दोषस्य परिहारः भवेत्। अत्र व्यभिचारी भावानां नामानि वाचकत्वं यदि भवति तर्हि दोषोऽयं विद्यते। द्वितीयो रसस्य स्वशब्दवाच्यत्वं, यत्र रसपदस्य अर्थात केवलं रसपदस्य वाचकत्वं तथा च शृंगारादि अष्टरसानां नामानि इति पदानां कथनं भवति तदा स्वशब्दवाच्यता रसस्य इति दोषः वर्तते। उदाहरणं तामनंग जय मंगल श्रियं किंचिदुच्च भुज मूललोकितां नेत्रयो कृतवतो अस्य गोचरे कोप्यजायत रसो निरंतरः। अत्र रसो इति पदस्य अत्र कथनम, अत्र रसपदस्य कथनं करणेन स्वशब्दवाच्यत्वं प्राप्यते। द्वितीय है श्रृंगारादि शब्दस्य वाचनम। आलोक्य कोमल कपोल तलाभिषिक्त व्यक्तानुरागसभगामभिराम मूर्तिं पश्यैष बाल्यमतिवृत्य विवर्तमानः श्रृंगारसीमनी तरंगितमातनोति। अत्र एकस्य रसस्य श्रृंगारस्य वाचकत्वेन श्रृंगार इति शब्दस्य कथनेन स्वशब्दवाचकत्व दोषः
प्रतीयते। अनेनैव तृतीय स्थायी भाव स्वशब्दवाचकत्वम्। यत्र स्थायी भावानां वाचकत्वं कथनं वा विधीयते तत्र दोषोऽयं ज्ञायते। यथा उदाहरणे संप्रहारे प्रहरणै प्रहाराणां परस्परं ठणत्कारै श्रुतगतै रुत्साह तस्य कोऽप्यभूत्। अत्र उत्साह एक स्थायी भाव है। उत्साह इति पदस्य स्थायी भावस्य कथनं वाचकत्वं करणेन अत्र दोषो वर्तते। अनेनैव अनुभाव कष्टकल्पना। यत्र अनुभवस्य अवबोधनार्थे कष्टत्वं प्राप्यते अनुभूयते तत्र अनुभवानां कल्पना कष्टकारी भवेत्। यदा कष्टत्वेन अनुभवानां ज्ञानं रसिकः अनुभवति, यदा अत्यधिक परिश्रमेण अनुभवानाम् अनुभवं भवति तत्र दोषो अयं ज्ञायते। अनेनैव उदाहरणे कर्पूरधूलि धवल द्युतिपूर द्योतदिङ्मण्डले शिशिररोचिषि तस्य यूनः लीलान् शिरों सुखनिवेश विशेष क्लप्ति व्यक्तस्तनोन्नति रघुन्नयना वनोसा। कर्पूर पराग समाः शुभ्रा कर्पूर सदृश शुभ्रवर्णा पूर्ण ज्योत्स्ना युक्त चंद्रस्य उदय सति पूर्णिमाया चंद्रस्य उदय सति शीर्षि अंशुकं निवेशेन अंशुकं दुकुलमिति निवेशेन शीर्षि वैशिष्टेन स्वस्तनोन्नति प्रदृश्यमाणा स्वकुच कलशानां प्रदर्शनं कुर्वन् इत्यर्थः नायिका तं युवकं दृग्गोचरा अभवत् इति। अत्र नायकस्य मनसि समुत्पन्नानाम् अनुभवानां वर्णनं नैव दृष्टम्, अत एव कष्टत्वेन ज्ञानं भवति। नायकस्य मनसि ये अनुभवाः वर्तन्ते तेषाम् अनुभवो रसादिकानां ज्ञानं कष्टत्वेन भवति अनुभवानाम्। अनेनैव दोषो अयं वर्तते। अनेनैव विभाव कष्टकल्पना दोषः। यत्र विभावानां ज्ञानं कष्टत्वेन यथा अनुभवानां ज्ञानं कष्टत्वेन भवति तथैव विभावानां ज्ञानं कष्टत्वेन यदि भवति आलम्बन उद्दीपनं वा विभावः क इति ज्ञानं कष्टत्वेन प्राप्यते तत्र दोषोऽयं विद्यते। उदाहरणे परिहरति रतिं मतिं लुनीते स्खलति भृशं परिवर्तते च भूयः इतिवत् विषमा दशास्य देहं परिभवति प्रसवं किमत्र कुर्मः। अत्र रति परिहारादीनाम् अनुभवानां स्थिति तु करुणादिपदेन करुणभयानक विभत्सादिरसेषु एव भवति। श्रृङ्गाररसस्य कामिनी रूपालम्बन विभावस्य ज्ञानम् अत्र कष्टत्वेन भवति, अतः दोषो अयं विद्यते। अनेनैव प्रतिकूल विभावादिवर्णनं। यत्र प्रकृतरसस्य प्रतिकूल विभाववर्णनं भवेत् अर्थात प्रकृतरसस्य विभाववर्णनं प्रतिकूलत्वं तत्र दोषोऽयं ज्ञायते। यथा प्रसादे वर्तस्व प्रकटय मुदं संत्यज्य रुषः प्रिये शुष्यन्त्यंग नान्यमृतमिव ते सिंचत्वचः निधानं सौख्यानां क्षणमपि अभिमुखं स्थापये मुखं न मुग्धे प्रत्येतुं प्रभवति गतः कालहरिणः। अत्र एका नायिका रुष्टा, नायकः तं प्रसन्नं कर्तुं कथयति। अत्र रुष्टनायिकां प्रति नायकस्य कथनं यत् कालं मृगः यौवनः इत्यर्थः वारमेकं गच्छति न पुनरागच्छति, अतः क्रोधं मा कुरु इत्याशयः। अत्र श्रृंगारस्य प्रतिकूलं यौवनस्य अस्थिरता अनित्यता वा यौवनम् अस्थिरम् अनित्यं वा इति श्रृंगारस्य प्रतिकूलत्वं। यतोहि अनित्यता वा प्रकाशनं कृतं तथापि एतादृशी स्थितिः तु शान्तरसे भवेत्। आत्मायाः चेतनत्वं वा नित्यत्वं किन्तु शरीरस्य अनित्यत्वम् इति शान्तरसे शोभनं वर्तते, किन्तु अत्र श्रृंगाररसे तस्य वर्णनम् इति प्रतिकूलविभावादिवर्णनं वर्तते। अतः एतादृशी स्थितिः तु शान्तरसे भवेत्। निर्वेदरूपे व्यभिचारी भावस्य प्रतिपादनमपि प्रकृतश्रृंगाररसस्य प्रतिकूलत्वेन
विभाव व्यभिचारी भावयो प्रतिकूल वर्णन दोषो अयम विद्यते। अनेन प्रकारेण दीप्ति पुनः पुनः अर्थात कश्चित् रसस्य पुनः पुनः प्रकाशनम्, एकवारं तस्य रसस्य वर्णनम् अभवत्, तथैव पुनः पुनः वारं वारं तस्य रसस्य यदि स्थापनं भवेत् तत्र अयं दोषः गण्यते। यथा कालिदासाचार्येण कालिदासमहोदयेन कुमारसम्भवस्य चतुर्थ सर्गे अनङ्गस्य भस्मीकृते कामदेवस्य भस्मीभूतस्य देहस्य कृते सति रतिविलापस्य वर्णनं वारं वारं कृतं। चतुर्थ सर्गे रतिविलापः एकवारं पुनश्च द्विवारम् अनेनैव प्राप्यते, तत्र दोषोऽयं ज्ञायते। अष्टमो भेदः अकाण्डे प्रथनं यदा अनवसरे अवसरः नास्ति तथापि तस्य प्रथनम् अर्थात विस्तारं भवेत्, सहसैव कारणं विनैव रसस्य विस्तारं प्राप्यते। अतीव विस्तारं यदि भवेत् रसस्य तदा दोषोऽयं भवति। यथा वेणीसंहारस्य द्वितीयाङ्के भीष्मादिवीराणां मरणं प्रारम्भे सति भानुमत्या सह दुर्योधनस्य संभोगशृङ्गारवर्णनं प्राप्यते इति अनुचितवर्णनेन अनवसरे दोषोऽयं विधीयते। अनेनैव अकाण्डे छेदनम् अनवसरे रसस्य अवच्छेदनं, यदा अनुचित स्थाने रसस्य छेदनं भङ्गं वा दृश्यते, रसस्य चर्मोत्कर्षत्वेन विरामः क्रियते, सहसा विरामः क्रियते चर्मोत्कर्षणेनैव, तदा दोषोऽयं ज्ञायते। यथा उदाहरणे महावीरचरितस्य द्वितीयाङ्के रामपरशुरामयोः संवादेन वीररसस्य चर्मोत्कर्षः प्राप्यते। तदैव रामस्य कथनं कंकणं मोचनाय गच्छामि इति, अर्थात यतो वीररसस्य वर्णनं किन्तु सहसैव शृङ्गाररसस्य प्रारम्भं कथनं रामस्य इति प्रथनच्छेदः अकाण्डे छेदनम् इति सहृदयानां हृदये वीररसस्य अनुभूतिं प्रति बाधा प्राप्ते दोषोऽयं ज्ञायते। अनेनैव अंगरसस्य विस्तारम्, अंग इति प्रधानरसस्य न विस्तारं किन्तु अप्रधानरसस्य विस्तारम्। अंगिरसस्य प्रधानं विस्तारं तु न क्रियते, किन्तु अंगरसस्य अर्थात अप्रधानरसस्य विस्तारं यदि प्राप्यते तत्र दोषोऽयं वर्तते। अथवा यत्र अंगस्य अप्रधानस्य रसस्य अथवा गौणपात्रस्य पात्रस्य नायकस्य न किन्तु स नायकस्य वा अपरपात्रस्य यदि अधिक विस्तारपूर्वकं वर्णनं प्राप्यते तदा दोषोऽयं वर्तते। यथा कश्मीरवासिनस्य भर्तृमेण्ठकवे हयग्रीववध नाटके यत्र विष्णु प्रधान नायकः, हयग्रीववध नाटके विष्णु नायकः अस्ति, तथापि प्रतिनायकदैत्य हयग्रीवस्य वर्णनं विस्तारपूर्वकं कृतं कविना। जलकेली वनविहार रथोत्सवादीनां वर्णनेन अत्र दोषोऽयं, प्रतिनायकस्य विस्तारेण यदि वर्णनं भवति तदा अयं दोषः वर्तते। अनेन वर्णनेन नायकस्य प्रतापातिशयस्य वृद्धि न भवति, नायकस्य प्रतापस्य अतिशयवृद्धि न भवति प्रतिनायकस्य विस्तारवर्णनेन। अतः प्रतिनायकस्य वा अंगरसस्य अधिक विस्तारपूर्वकं वर्णनं न कर्तव्यम् इति कथितम्। अनेनैव अंगिरसस्य वा पात्रस्य वा विस्मरणं वा अर्थात अंगिरसं वा मुख्यपात्रस्य वर्णनं विस्मृतं यदा भवति तत्र दोषोऽयं वर्तते। कथं? यथा अंगिरसस्य अर्थात प्रधानरसस्य वा प्रधानपात्रस्य मुख्यनायकस्य वा नायिकाया वा विस्मरणं भवेत् इति तत्र दोषोऽयं
ज्ञायते। कथम? यथा रत्नावली नाटिकायां चतुर्थांके सिंगलेश्वरस्य कंचुकी वाभ्रव्यस्य आगमने विजयवर्माया वृत्तान्तं श्रवणे नायको उदयनः रत्नावलीं मुख्यनायिकां विस्मृतवान्। सागरे निमग्ने यस्या रत्नावल्याः अपरनाम सागरिका तस्या विस्मृतिकारणेन दोषो अयम् अत्र ज्ञायते। अनेनैव प्रकृतीनां विपर्ययः यत्र प्रकृत्या औचित्यस्य परित्यागं कृत्वा विपरीतवर्णनं क्रियते तत्र दोषो अयं वर्तते। श्रृंगार, हास्य, करुण, अद्भुत रसानां दिव्य अदिव्य प्रकृति नायकानां वर्णन विषये ये औचित्य प्राप्यते तस्य प्रतिपादनम् एव भवेत्। भ्रकुटिरहित क्रोधस्य, स्वर्ग पातालगमन, समुद्रलंघन आदीनां वर्णनं दिव्य प्रकृतिनायकानां कृते करणीयम्। यत्र एतादृशी स्थितिः न प्राप्यते तत्र दोषोऽयं गण्यते। नायकानां प्रकृति दिव्यादिव्य दिव्य अदिव्य प्रकारत्रयाः भवति। दिव्य इंद्र अदिव्य वत्सराजः उदयनः दिव्यादिव्य नायकः अवतारधारी रामः कृष्णः इत्यादयः मन्यन्ते। अनेनैव त्रयोदश रसदोषः अनंगस्य वर्णनम् अर्थात अनुपकारक रसस्य वर्णनम्। प्रधान रसस्य अनुपकारकस्य वर्णनं भवेदिति दोषोऽयं विद्यते। यथा कर्पूर मंजरीं नाटिकायां प्रथम यवनिकानन्तरं नायिकायाः देवी विभ्रमलेखयाः कृतं स्वकृतं वसंतवर्णनं तिरस्कृत्य अर्थात नायिकायाः वर्णनं तिरस्कृत्य स्ववर्णनं तिरस्कृत्य बंदीजनानां वसंतवर्णनस्य संकीर्तनं प्रशंसनं वा कृतं नृपेण इति अर्थात स्ववर्णनं तिरस्कारं नायिकायाः वर्णनस्य तिरस्कारं कृत्वा बंदीजनानां वर्णनस्य संकीर्तनं प्रशंसनं वा कृतं नृपेण इति दोषोऽयं वर्तते। अनेन प्रकारेण मम्मटाचार्येण प्रमुखरूपेण स्वरग्रन्थे रसस्य अपकर्षकानां दोषानां विवेचनं कृतम्। अर्थात दोषाः यथा शरीरे काणत्व खंजत्व इत्यादयः वर्तन्ते तथैव आत्मायाः काव्यस्य आत्मारसः रसस्य अपकर्षकाः ये दोषाः सन्ति तेषां वर्णनं मम्मटाचार्येण कृतम् इति अलम्।